सुस्वागतं व्याहरामः स्वागतं व्याहरामः सुस्वागतं व्याहरामः। भारतीय विद्याभवनस्य संस्कृतोत्सवे ह्यस्मिन् शुभदिने आगतेभ्यो गण्येभ्यो वयं सादरं सविनयं हार्दं सादरं सविनयं हार्दं स्वागतं व्याहरामः सुस्वागतं व्याहरामः। स्वकीय विद्याधारां प्रेम्णा शिष्येभ्यः सदा वर्षितेभ्यः भारतीय संस्कृति संरक्षणं कृतवद्भ्यः प्रणामपूर्वकं कृतवद्भ्यः प्रणामपूर्वकं स्वागतं व्याहरामः सुस्वागतं व्याहरामः। सुरभाषा वैदुष्यं लब्ध्वा संस्कृतवाङ्मयमस्तके धृत्वा सरस्वती देव्यानुग्रहं लब्ध्वा सारस्वतसेवां कृतवद्भ्यः सारस्वतसेवां कृतवद्भ्यः स्वागतं व्याहरामः सुस्वागतं व्याहरामः। नैकशाला विद्यार्थिभ्यः विद्यार्थीनां मातापितृभ्यः स्पर्धालूनां परीक्षकेभ्यः सर्वेभ्यः सुस्वागतं कुर्मः सर्वेभ्यः सुस्वागतं कुर्मः स्वागतं व्याहरामः सुस्वागतं व्याहरामः। भवताम् आगमनं तोषकरं भवतां बोधनं सन्मार्गप्रदं भवतां हृदयं सुसंस्कृतमयं संस्कृतोत्सवे हार्दं स्वागतं संस्कृतोत्सवे हार्दं स्वागतं स्वागतं व्याहरामः सुस्वागतं व्याहरामः स्वागतं स्वागतम्।